मत्स्यत्रय कथा कस्मिंश्चित् जलाशये अनागत विधाता प्रत्युत्पन्न मतिः यद् भविष्यः चेति त्रयो मत्स्याः सन्ति। अथ कदाचित् तं जलाशयं दृष्ट्वा गच्छद्भिः मत्स्यजीविभिः उक्तम्, अहो बहु मत्स्योऽयं ह्रदः, कदाचिदपि न अस्माभिः अन्वेषितः। तद् अद्य तावत् आहारवृत्तिः सञ्जाता, सन्ध्यासमयः च संवृत्तः, ततः प्रभाते अत्र आगन्तव्यम् इति निश्चयः। अथ तेषां तत् कुलिशपातोपमं वचः समाकर्ण्य अनागत विधाता सर्वान् मत्स्यान् आहूय इदम् ऊच्ये, अहो श्रुतं भवद्भिः यत् मत्स्यजीविभिः अभिहितं, तत् रात्रौ एव गम्यतां किञ्चित् निकटं सरः, तत् नूनं प्रभातसमये मत्स्यजीविनः अत्र समागम्य मत्स्यसञ्चयं करिष्यन्ति। एतत् मम मनसि वर्तते तन्न युक्तं साम्प्रतं क्षणम् अपि अवस्थातुम्। तदा कर्ण्य प्रत्युत्पन्न मतिः प्राह, अहो सत्यम् अभिहितं भवता, परं समये प्राप्ते यथोचितं कर्तव्यम्। अथ तत् समाकर्ण्य प्रोच्चैः विहसि यद् भविष्यः प्रोवाच, अहो न भवद्भ्यां मन्त्रितं सम्यक् एतत्, यतः किं वाङ्मात्रेण अपि तेषां पितृपैतामहम् एतत् सर त्यक्तुं युज्यते। यदि आयुः क्षयः अस्ति तत् अन्यत्र गतानाम् अपि मृत्युः भविष्यति एव। उक्तं च अरक्षितं तिष्ठति दैवरक्षितं, सुरक्षितं दैवहतं विनश्यति, जीवत्यनाथोऽपि वने विसर्जितः, कृतप्रयत्नोऽपि गृहे विनश्यति। तत् अहं न यास्यामि, भवद्भ्यां च यत् प्रतिभाति तत् कर्तव्यम्। अथ तस्य तं निश्चयं ज्ञात्वा अनागत विधाता निष्क्रान्तः सह परिजनेन तत्प्रातः जालेन बद्धः प्रत्युत्पन्न मतिः मृतवत् आत्मानं सन्दर्श्य स्थितः। धीवराः तं जालात् बहिः अक्षिपन्, ततः जालात् अपसारितः यथाशक्ति उत्प्लुत्य गभीरं नीरं प्रविष्टः। धीवरैः यद्भविष्येण सह तत्सरः निर्मस्यतां नीतम्। अतोऽहं ब्रवीमि, अनागत विधाता च प्रत्युत्पन्नमतिस्तथा, द्वावेतौ सुखमेधेते यद्भविष्यो विनश्यति।